गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः। हिरण्याक्षं तावत् वरदभवदन् वेक्षणपरं सरन्तं साम्वर्ते पयसि निजजङ्गा परिमिते भवद्भक्तो गत्वा कपटपडुतीर्नारदमुनिः चनैरुचे नन्दन् तनजमभि निन्दं स्तव बलम् अमायावी विष्णु हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किमिदमिति देनापि कदितः नदन् क्वासौ इति स मुनिना दर्शितपतो भवन्तं सम्प्रापत् धरणिधरमुत्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुधरैः दुरुक्तैर्भित्यन्तं तिदिसुदमवज्ञाय भगवन् महीं दृष्ट्वा तंष्ट्रा शिरसि चकितां स्वेन महसा भयोतावादाय प्रसभमुदयुङ्क्ता प्रमृतवितौ गदापाणो दैत्ये त्वमपि ह्रीदो नतकतो नियुद्धेन क्रीडन् घडघडरवोत् कुष्ठवियता रणालोकौत्सुक्यान् मिलति सुरसङ्गे धृतममुं निरुन्ध्य सन्त्यातः प्रथममिति धात्रा जगदिशे गदोन्मत्ते तस्मिन् तव खलु गदायां दिदिभुवो गदागादाद्भूमौ जडिति पतियायाम् अहह भोः मृदु स्मेरस्यस्त्वं धनुजकुलनिर्मूलनचनं महाचक्रं स्मृत्वा करभुवि ददानो रुरुशिषे ततः शूलं काल प्रदिमऋषि दैत्ये विसृजति त्वयि सिन्धत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या सकलु विदितं स्वां समदनोत् गलन्माये मायाः त्वयि किल जगन्मोहनगरी भवच्चक्रज्योतिष् गणलवणिपातेन विदुते तदो मायाचक्रे विदतदगणरोषान्तमनसं गरिष्ठाभिर्मुष्टि प्रकृतिभिः अभिनन्दमसुरं कराग्रेण स्वेन श्रवणपथमूले निरवतिः महाकायः सोऽयं तव करसरोजप्रमदितो गलद्रक्तो वक्त्रात् अबददृशुभिः श्लाघितहतिः तदा त्वामुत्ताम प्रमदभरविद्योधिहृदयाः मुनीन्द्रा सान्द्राभिः सुधिपिरनुवन् अत्वरधनुम् त्वजिच्छन्दो रोम स्वभिकुशकनक सक्षिषु कृतं चतुर्होतारोङ्क्रौ सृकपिवदने चोदरयिडा ग्रहाजिह्वायां ते परपुरुषकर्णे च समसः विभो सोमो वीर्यं वरदकलते सेप्युपसतः मुनीन्द्रैरित्यादिस्तवनमुकरैर्मोतितमणाः महीयस्यामूर्त्या विमलधरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुकरसविहारी मधुरिपो निरुन्त्यारोकं मे सकलमपि वातालयपते गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः।